ब्राह्मणोक्षमुखमासीत् बाहु राजन्यः कितः ऊरु सूर्यो जायत शोधाद्वायच प्राणसमुखाग्निरजायत नाभ्याः आसीदन्तक्षगोषेष्ठोर्द्योः समवतदा ब्रह्मभूषिषा श्रोता तदा लोकान् कल्पयेन हविषा देवादिनमदन्वसा वसन्तोषासि राज्यं केक्मैद्वः सतभिः सप्तास्यासन् परिदर्शिः सप्तभिदाः कृताः देवादिनन्दन्वानावदमुरुगम् अजुम्बाजनेन जनमयजन्तदेवासानि कर्माणि प्रथमान्यासन्नाते हनाकं महिमानः सदन्यत्रपूर्वे साध्याः सन्ति देवाः समृद्धाः विद्वेरसा च विवकर्मणः समर्थताग्रे सचरता विदधोपमेति तन्वतते विद्वारान्मये वेदाहमेदं पूर्वं महान्त्यमादिशवर्णं तमतः परसादातमेव विद्यातिमतिमेति नान्यः पन्था विजते जनाय प्रजापतिशति गर्भयन्तर्जायमानो बहुधा विजायते तसजोनि